श्रीगणेशाय नमः। अथ श्री बुध स्तोत्र विनियोगः। अस्य श्री बुध स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः। बुधो देवता बुध प्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये। कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये। कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये। कलानिधितनुजातं करुणारसवारिधिं
कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे
मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं
मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं
मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं
मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे
मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातो माश्रितार्तिनिवारणम् आदितेयकुलाराध्य माशु सिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे
मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् श्रीबुधदेवार्पणमस्तु।